మీ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. ब्रह्मण उपहरते कर्पूरगौरं करणावतारं संसारसारं भुजगेन्द्रहारं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके महाकाली महालक्ष्मी महासरस्वती चन्द्रघण्टा दुर्गायै नमः। दिव्यानन्द प्रदक्षिणं समर्पयामि हस्तेन आत्मरक्षां धारयामि। जगदम्ब विश्वपालिनी माता की महितमनोन्मणि मंगलदायिनी महितमनोन्मणि माहेश्वरी श्री महितेश्वरी त्रिगुणरूपिणी त्रिभुवनेश्वरी त्रिपुरसुंदरी मंगलमिदे गुरुमा मंगलमिदे गुरुमा मंगलम इदे गुरुमा। पादवृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणम् अविरासञ्जुहोदन यस्य भान्विरश्मयो यस्य केतवः यस्येमाविश्वा भुवनानि सर्वा सकृत्तिकाभिरपि संवसानः अग्निर्नो देवस्तु विजे दधातु सांग्रहण्येष्ट्यायजते जनतागुं संगृह्णामीति द्वादशारत्नीरशना भवति द्वादश मासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वे मुञ्जाः ऊर्जमेवावरुन्धे चित्रा नक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै। महाकाली महालक्ष्मी महासरस्वती चन्द्रघण्टा दुर्गायै नमः।